विश्वोद्भवनमनोद्भवश्च वो नमो नमो मृगेभ्यश्च वो नमो नमः श्रवयेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च विशुदे च नमो एवग्रीवाय च श्रीगन्धाय च नमः कवदने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीविष्णाय च नमो वीरणङ्गमाय च ईश्वरे च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो रुद्राय च सरुद्वने च